एकोनविंशः सर्गः रामप्रतिज्ञा। ततः प्रियममित्रघ्नो वचनं मरणोपमं श्रुत्वा न विव्यथे रामः कैकेयीं चेदमब्रवीत्। एवमस्तु गमिष्यामि वनं वस्तुमहं त्वितः जटाचीरधरो राज्ञः प्रतिज्ञामनुपालयन्। इदं तु ज्ञातुमिच्छामि किमर्थं मां महीपतिः नाभिनन्दति दुर्धर्षो यथा पूर्वमरिन्दमः। मन्युर्न च त्वया कार्यो देवि ब्रूमित्तवाकृतः। यास्यामि भव सुप्रीता वनं चीरजटाधरः। हितेन गुरुणा पित्रा कृतज्ञेन नृपेण च नियुज्यमानो विस्त्रब्धः किन्न कुर्यामहं प्रियम् अलीकं मानसं त्वेकं हृदयं दहतीव मे स्वयन्नः मां राजा भरतस्याभिषेचनम्। अहं हि सीतां राज्यं च प्राणानिष्टान् धनानि च हृष्टो भ्रात्रे स्वयं दद्यां भरताया प्रचोदितः। किं पुनर्मनुजेन्द्रेण स्वयं पित्रा प्रचोदितः तव च प्रियकामार्थं प्रतिज्ञामनुपालयन्। तदाश्वासय ह्रीमन्तं किन्मिदं यन्महीपतिः वसुधासक्तनेनो मन्दमश्रूणि मुञ्चति। गच्छन्तु चैनानयितुं दूताः शीघ्रजवैर्हयैः भरतं मातुलकुलादद्येव नृपशासनात्। दण्डकारण्यमेषोऽहमितो गच्छामि सत्वरः अविचार्य पितुर्वाक्यं समावस्तुं चतुर्दश। सा हृष्टा तस्य तद्वाक्यं श्रुत्वा रामस्य कैकेयी प्रस्थानं श्रद्धधाना हि त्वरयामास राघवम्। एवं भवतु यास्यन्ति दूताः शीघ्रजवैर्हयैः भरतं मातुलकुलादुपावर्तयितुं नराः। तव त्वहं क्षमं मन्ये नोत्सुकस्य विलम्बनम्। राम तत्समादितः शीघ्रं वनं त्वं गन्तुमर्हसि। व्रीडान्वितस्वयं यच्छ नृपस्त्वां नाभिभाषते नैतत्किञ्चिन्नरश्रेष्ठ मनुरेषोपनीयतां। यावत् वन्नवनं यातः पुरतस्मादभित्वरन् पिता तावन्न ते राम स्नास्यते भोक्ष्यते वा। धिक्कष्टमिति निश्वस्य राजा शोकपरिप्लुतः मूर्छितो न्यपतत्तस्मिन् पर्यङ्के हेमभूषिते। रामोऽप्युत्थाय राजानं कैकेय्याभिप्रचोदितः काशयेवाहतो वा जीवनं गन्तुं कृतत्वरः। ततप्रियमनार्याया वचनं दारुणोदयं श्रुत्वा गतव्यथो रामः कैकेयीं वाक्यमब्रवीत्। नाहमर्थपरो देवी लोकमावस्तुमुत्सहे विद्धि मामृषभिस्तुल्यं केवलं धर्ममास्थितं। यदत्र भवतः किञ्चिच्छक्यं कर्तुं प्रियं मया प्राणानपि परित्यज्य सर्वथा कृतमेव तत्। न ह्यतो धर्मचरणं किञ्चिदस्ति महत्तरं यथा पितरिशुश्रूषा तस्य वा वचनक्रिया। आनुक्तोऽप्यत्र भवता भवत्या वचनादहं वने वत्स्यामि विजने वर्षाणिह चतुर्दश। न नूनं मयि कैकेयी किञ्चिदाशंससे गुणं यद्राजानमवोचस्त्वं ममेश्वरतरा सती। यावन्मातरमापृच्छे सीतां चानुनयाम्यहं ततोऽद्यैव गमिष्यामि दण्डकानां महद्वनं। भरतः पालयेद्राज्यं शुश्रूषयेच्छा पितुर्यथा तथा भवत्या कर्तव्यं स हि धर्मः सनातनः। स रामस्य वचः श्रुत्वा भृशं दुःखहतः पिता शोकादशक्नुवन् वक्तुं प्ररुरोधमहास्वनं। वन्दित्वा चरणौ रामो विसञ्ज्ञस्य पितुस्तथा कैकेय्याश्चाप्यनार्याय निष्पपातमहाद्युतिः। स रामः पितरं कृत्वा कैकेयीं च प्रदक्षिणं निष्क्रम्यान्तः पुरात् तस्मात् स्वं ददर्श सुहृज्जनं। तं बाष्परिपूर्णाक्षः पृष्ठतोऽनुजगामः तक्ष्मणः परमक्रुद्धः सुमित्रानन्दवर्धनः। आभिषेचनिकं भाण्डं कृत्वा रामः प्रदक्षिणं शनैर्जगाम सापेक्षो दृष्टिं तत्र विचालयन्। न चास्य महतीं लक्ष्मीं राज्यनाशोपकर्षति लोककान्तस्य कान्तत्वाच्छीतरश्मेभिरेव क्षपा। न वनं गन्तुकामस्य त्यजतश्च वसुन्धरा सर्वलोकादिगस्येव लक्ष्यते चित्तविक्रिया। प्रतिषिध्य शुभं छत्रं व्यजने च स्वलङ्कृते विसर्जयित्वा स्वजनं रथं पौरांस्तथा जनान् धारयन्मनसा दुःखमिन्द्रियाणि निगृह्य च प्रविवेशात्मवान्वेष्म मातुरप्रियशंसिवान्। सर्वोऽह्यभिजनः श्रीमान् श्रीमतः सत्यवादिनः नालक्षेत रामस्य किञ्चिदाकारमानने उचितं च महाबाहुर्न जहौ हर्षमात्मनः। शारदः समुदीर्णांशुः चन्द्रस्तेज इवात्मजं वाचा मधुरया रामः सर्वं सम्मानयन् जनं। मातुः समीपं धर्मात्मा प्रविवेश महायशाः तङ्गुनैः सम्मता प्राप्तो भ्राता विपुलविक्रमः। सौमित्रिरनुवव्राजा धारयन् दुःखमात्मजं प्रविश्य वेश्मातिभृशं मुदान्वितं।
समीक्षतां चार्थविपत्तिमागतां न चैव रामोऽत्र जगाम विक्रियां सुहृज्जनस्यात्मविपत्तिशङ्कया इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितामयोध्याकाण्डे रामप्रतिज्ञा नाम 19 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।